श्रीमद् रामायणे सुन्दरकाण्डे त्रयोविंशः सर्गः। इत्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निर्जगामः। निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तःपुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुवुः। ततः सीतामुपागम्य राक्षस्य क्रोधमूर्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन्। पौलस्तस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहुमन्यसे। ततस्त्वेकजठा नाम राक्षसी वाक्यमब्रवीत्। आमन्त्र्य क्रोधतां राक्षी सीतां करदलोदरीं। प्रजापतीनां षण्णां तु चतुर्थो यः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः। पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसः सुतः। नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः। तस्य पुत्रो विशालाक्षी रावणः शत्रुरावणः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे। ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत्। विवर्त्य नयने कोपात् मार्जारसदृशिक्षणा। येन देवात्रयस्त्रिंशत् देवराजश्च निर्जिताः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। ततस्तु प्रगसा नाम राक्षसी क्रोधमूर्छिता भर्त्सयन्ती तदा घोरम् इदं वचनमब्रवीत्। वीरोऽसिक्तस्य शूरस्य सङ्ग्रामेष्व निवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लप्स्यसे। प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः। समृद्धं श्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः। अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत्। असकृद्देवतायुद्धे नागगन्धर्वदानवाः। असकृद्देवतायुद्धे नागगन्धर्वदानवाः निर्जिताः समरे येन स ते पार्श्वमुपागतः। तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वं नेत्ससेदमे। तदस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत्। यस्य सूर्यो न तपति भीतो यस्य च मारुतः। नवादिशासितापाङ्गी किं त्वं तस्य न तिष्ठसि। पुष्पवृष्टिं च तरवो मुमुचुर्यस्य वै भयात्। शैला च शुभ्रूपानीयं जलदाच्च यदेच्छति। तस्य नैरृतराजस्य राजराजस्य भामिनी किं त्वं न कुरुषे बुद्धिं भार्या ते रावणस्य हि। साधु ते तद्वदो देवी कथितं साधु भामिनी। गृहाण सुस्मिते वाक्यम् अन्यथा न भविष्यसि। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे त्रयोविंशः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय। श्रीमद् रामायणे सुन्दरकाण्डे चतुर्विंशः सर्गः। ततः सीतां तमस्तास्ता। राक्षस्यो विकृताननाः परुषं परुषानार्य ऊचुस्तां वाक्यमप्रियं। किं त्वम् अन्तःपुरे सीते सर्वभूतमनोहरे महार्घशयनोपेते न वासमनुमन्यसे। मानुषी मानुषस्यैव भार्या त्वं बहुमन्यसे प्रत्याहर मनोरामात् न त्वं जातु भविष्यसि। त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारम् उपसङ्गम्य विहरस्व यथा सुखं। मानुषी मानुषं तं तु राममिच्छसि शोभने राज्यात् भ्रष्टम् असिद्धार्थं विक्लवं त्वम् अनिन्दिते। राक्षसीनां वचः श्रुत्वा सीता पद्मनिभीक्षणा नेत्राभ्याम् अश्रुपूर्णाभ्याम् इदं वचनमब्रवीत्। यदिदं लोकविद्विष्टम् उदाहरत सङ्गताः नैतन्मनसि वाक्यं मे किल्बिषं प्रतिभाति वः। न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं गातत मां सर्वा न करिष्यामि वो वचः। दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः तं नित्यम् अनुरक्तास्मि यथा सूर्यं सुवर्चला। यथा शशी महाभागा शक्रं समुपतिष्ठति अरुन्धती वसिष्ठं च रोहिणी शशिनं यथा। लोपामुद्रा यथागस्त्यं सुकन्या च वनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा। सौदासं मदयन्तीव केशिनी सगरं यथा नैषधं दमयन्तीव भैमी पतिम् अनुव्रता। तथाहम् इक्ष्वाकुवरं रामं पतिम् अनुव्रता। सीताया वचनं श्रुत्वा राक्षस्य क्रोधमूर्छिताः भर्त्सयन्ति स्म परुषैः वाक्यैरावणचोदिताः। अवलीनः स निर्वाक्यो हनुमान् शिंशपाद्रुमे सीतां सन्तर्जयन्तीस्ताः राक्षसीरशृणोत्कपिः। तामभिक्रम्य संक्रुद्धा वेपमानां समन्ततः वृषं संलिलिहुर्दीप्तान् प्रलम्बान् दिशनच्छदान्। ऊषुच्च परमक्रुद्धाः प्रहृत्यासु प्रश्वदान् नेयमर्हति भर्तारं रावणं राक्षसाधिपं। संवत्स्यमाना भीमाभिः राक्षसीभिर्वरानना सा बाष्पम् अपमार्जन्ती शिंशपां तामुपागमत्। ततस्तां शिंशपां सीता राक्षसीभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता। तां कृशां दीनवदनां मलिनामम्बरधारिणीं वत्सयां चक्रिरे सीतां राक्षस्यस्तां समन्ततः। तां कृशां दीनवदनां मलिनामम्बरधारिणीं वत्स्यां चक्रिरे सीतां राक्षस्यस्तां समन्ततः। ततस्तां विनता नाम राक्षसी भीमदर्शना अब्रवीत् कुपिताकारा कराला निर्नदोदरी। सीते पर्याप्तमेतावद् भर्तुस्नेहो निदर्शितः। सर्वत्राधिकृतं भद्रे व्यसनायोपकल्पते परितुष्टास्मि भद्रं ते मानुषस्ते कृतो विधिः। ममापि तु वचः पत्यं ब्रुवन्त्या कुरु मैथिली रावणं भज भर्तारं भर्तारं सर्वरक्षसां विक्रान्तं रूपवन्तं च सुरेशमिव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियदर्शनं। मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रय दिव्याङ्गारकाद् वैदेही दिव्याभरणभूषिता। अद्य प्रभृतिः सर्वेषां लोकानाम् ईश्वरी भव। अग्ने स्वाहायता देवी शचीवेन्द्रस्य शोभने किं ते रामेण वैदेहि कृपणेन गतायुषा। एतदुक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्याम् अहे वयम्। अन्या तु विकटा नाम लम्बमानपयोधरा अब्रवीत् कुपिता सीता मुष्टिमुद्यम्य गर्जति। बहून्यप्रियरूपाणि वचनानि सुदुर्मते अनुक्रोशान् मृदुत्वाच्च सोढानि तव मैथिली। न च न कुरुषे वाक्यं हितं कालपुरःसरम् आनीतासि समुद्रस्य पारमन्ये दुरासदं। रावणान्तःपुरं घोरं प्रविष्टा चासि मैथिली। रावणस्य गृहे रुद्धाम् अस्माभिस्तु सुरक्षिता। न त्वां शक्तः परित्रातुम् अपि साक्षात् पुरन्दरः। कुरुष्व हितवादिन्या वचनं मम मैथिली। अलम् अश्रुप्रपादेन त्यज शोकम् अनर्थकं। भज प्रीतिं प्रहर्षं च त्यजयिता नित्यदैन्यता। सीते राक्षसराजेन सह क्रीडयता सुखम्। जानासि हि यथा भीरु स्त्रीणां यौवनमध्रुवं। यावन्न ते व्यतिक्रामेत् तावत् सुखमवाप्नुहि। उद्यानानि च रम्याणि पर्वतोपवनानि च सह राक्षसराजेन चरत्वं मदिरेक्षणे। त्रिसहस्राणि ते सप्त वशे स्थास्यन्ति सुन्दरी। रावणं भज भर्तारं भर्तारं सर्वरक्षसा। उत्पाट्य वा ते हृदयं भक्षयिष्यामि मैथिली। यदि मे व्याहृतं वाक्यं न यथावत् करिष्यसि। ततश्चण्डोदरी नाम राक्षसी क्रोधमूर्छिता भ्रामयन्ती महच्छूलम् इदं वचनमब्रवीत्। इमां हरिणलोलाक्षीं त्रासोत्कम्बिपयोधरां रावणेन कृतां दृष्ट्वा दौहृदो मे महानभूत्। यत्कृत्प्लीहमतोत्पीडं हृदयं सबन्धनम् आन्ध्राण्यपि तथा शीर्षं गादेयमिति मे मतिः कादेयमिति मे मतिः। ततस्तु प्रगसा नाम राक्षसी वाक्यमब्रवीत्। कण्ठमस्यानुशंसायाः पीडयाम किमास्यते। निवेद्यतां ततो राज्ञे मानुषी सा मृतेति स। नात्र कश्चन सन्देहः खादतेति स वक्ष्यति। ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत्। विषस्येमां ततः सर्वा समान् कुरुत पिण्डकान्। विपजाम ततः सर्वा विवादो मे न रोचते। पेयं मानीयतां क्षिप्रं लेह्यमुच्चावचं बहु। ततः शूर्पणखा नाम राक्षसी वाक्यमब्रवीत्। अजामुख्या यदुक्तं हि तदेव मम रोचते। सूराचानीयतां क्षिप्रं सर्वशोकविनाशिनी। मानुषं मांसमास्वाद्य नृत्यामोदनिकुम्बिलाम्। एवं संवत्स्यमाना सा सीता सुरसुतोपमा। राक्षसीभिः सुघोराभिः धैर्यमुत्सृज्य रोदिति। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे चतुर्विंशः सर्गः। श्री हरये नमः। श्री हरये नमः। श्री हरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।